श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणम् मैत्रेय जगुवाचे रथगुत्पन्न विज्ञाता अश्वधूक्षजपाशितम् स्मरन्तः आत्मदे भार्याम् विसृज्ये प्रावृजन् गृहात् दीक्षिता ब्रह्मसत्रेणे सर्वभूतार्थमेदस प्रतीच्याम् दिशिवेलायाम् सिद्धोऽभूद् यत्र जाजलिः तान्निर्जितप्राणमनोवचोदृशः दितासनानि शान्तसमानविग्रहाणि परेबले ब्रह्मणि योजितात्मनः सुरासुरेशोः सुरासुरेढ्यो ददृशे स्म नारदः तमागतम् रघुत्थायै प्रणिपत्याभिनन्द्य च पूजयित्वा यथा देशम् सुखासीनम् अथाब्रुवन् प्रतेतसगोचुः स्वागतम् ते सुरर्षे अद्य दिष्ट्या नो दर्शनम् गतः तव सङ्क्रमणम् ब्रह्मन् अभया यथा रवेः यदादिष्टम् भगवत शिवेनाधोक्षदेन चेन् तद्गृहेषु प्रसक्तानाम् प्रायतः क्षपितम् प्रभो तम् नः प्रद्योते याध्यात्मज्ञानम् दत्त्वार्थदर्शनम् येनाम् वसा तरिष्यामो दुष्तरम् तव सागरम् मैत्रेय उवाच यदि प्रचेतसाम् दृष्टो भगवान् नारदो मुनिः भगवत्युत्तमश्लोके आविष्टात्मा ब्रवीन्नृपाणि नारद उवाचे तज्जन्मतानि कर्माणि पदायुस्तन्मनोभजः नृणाम् येनेक विश्वात्मा सेव्यते हरिदीश्वरः किञ्जन्मभिः त्रिभिर्वेग शौक्लसावित्रयाज्ञैः कर्मभिर्वा त्रयी प्रोक्तैः पुंसोऽपि विबुधायुषा श्रुतेन तपसा वाक्यम् वचोभिः चित्तवृत्तिभिः बुद्ध्या वाक्यम् निपुणया बलेन इन्द्रियराधसा किं वा योगेन साङ्ख्येन न्यासस्वाध्याययोरपि किं वा श्रेयोभिः अन्यैश्च न यत्रात्मप्रदो हरिः शैकसा सर्वेषामात्मा ह्यवधिरर्थतः सर्वेषामपि भूतानाम् हरिरात्मात्मदप्रियः यथा तरोर्मूलनिषेचनेन तृप्यन्वितस्कन्दभुजोपशाखाः प्राणोदकाराच्चयथेन्द्रियाणाम् तथैव सर्वार्हणमच्युतेज्य यथैव सूर्यात् प्रभवन्ति वारः पुनश्च तस्मिन् प्रविशन्ति काले भूतानि भूमौ स्थिरजङ्गमानि पथाकरावेव गुणप्रवागः एतत्पदम् तज्जगदात्मनः परम् सकृद्विभातम् सवितुर्यथा प्रभाग यथा सवो जागृति सुप्तसङ्क्तयो द्रव्यक्रियाज्ञानभिदा भ्रमात्ययः यथा नभस्य भ्रतमः प्रकाशाः भवन्ति पूपा न भवन्ति अनुक्रमात् एवम् फले ब्रह्मणि शक्तयः स्वौ रजस्तमसप्तमिति प्रभाग तेनैकमात्मानमशेषदेहिनाम् कालम् प्रधानम् पुरुषम् परेशम् स्वतेजताब्दस्तगुणप्रवाहमात्मैकभावेन भजध्वम् अर्धा दिवया सर्वभूतेषु सन्तुष्ट्या येन केन वा सर्वेन्द्रियोपशान्त्या चतुष्यत्यासु जनार्दनः अपगतसकलेषणामलात्मनि अविरदमेजितभावनोपभूतः निजजनवसगत्वमात्मनो यन्न सरति छिद्रवदक्षरः सताम् हि न भजति कुवनेशिनाम् सयुज्याम् हरिरथनात्मदनप्रियो रसज्ञः श्रुतधनकुलकर्मणाम् मदैर्ये विदधति पापमहिञ्जनेषु सत्सु श्रियमनुचरतीम् यदर्थिनश्च विपदपदीम् विभुदांश्च यत्सपूर्णः न भजति निजभृत्यवर्गतन्द्रः कथम् गमम् गुच्छिधिजेत् पुमान् कृतज्ञः गा मैत्रेय उवाच इति प्रचेदसो राजन्नन्याश्च भगवत्कथाः श्रावयित्वा ब्रह्मलोकम् व्यजौ स्वाजम् दुवो मुनिः तेऽपि तन्मुखनिर्यातम् यशो लोकमलापकम् हरेर्निशम्यदत्पादम् ध्याचन्दः तद्गतिम् व्यजुः एतत्ते विहितम् क्षप्तः जन्माम् तम् परिवृष्टवान् प्रचेदसाम् नारदस्य संवादम् हरिकीर्तनम् श्रीसुक उवाच स एष उत्तानपदो मानवस्यानुवर्णितः वंशः प्रियव्रतस्यापि निबोधनृपसप्तम यो नारदात् आत्मविद्यामधिगम्य पुनर्महीम् भुक्त्वा विभज्य पुत्रेभ्यः ईश्वरम् समगात् पदम् इमान्तकौशालपिणोपवर्णिताम् क्षत्ता निशंन्याजित वादसत्कथाम् अजितवादसत्कथाम् प्रवृद्धभावोऽष्टकलाकुलो मुनेः तथा रमूर्ध्नाचरणम् हृदा हरिः विदुर उवाच सोऽयमद्य महायोगिन् भवता करुणात्मना
दर्शितः तमसः पारो यत्र किञ्चन गो हरिः। श्रीसुक उवाच इत्यानं यतमामन्त्रे विदुरो गजसाक्वयं स्वानां दिदृक्षु प्रगजौ ज्ञातीनां निर्वृताशयः। एतद्यः शृणुयाद्राजन् राज्ञां हर्यर्पितात्मनाम् आयुर्धनं यशस्वस्ति गतिम् ऐश्वर्यमाप्नुयात्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टादश साहस्र्यागां चतुर्थस्कन्धे प्रचेत उपाख्यानं नाम एकत्रिंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा।